रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषानपहंसि तुष्टा
रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताय श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताय श्रयतां प्रयान्ति रोगादशेषान् पहन्सि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषान् पहन्सि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताय श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताय श्रयतां प्रयान्ति रोगादशेषान् पहन्सि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषान् पहन्सि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताय श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताय श्रयतां प्रयान्ति रोगादशेषान् पहन्सि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषान् पहन्सि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताय श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताय श्रयतां प्रयान्ति रोगादशेषान् पहन्सि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषान् पहन्सि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताय श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताय श्रयतां प्रयान्ति रोगादशेषान् पहन्सि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषान् पहन्सि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताय श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताय श्रयतां प्रयान्ति रोगादशेषान् पहन्सि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषान् पहन्सि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताय श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताय श्रयतां प्रयान्ति रोगादशेषान् पहन्सि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषान् पहन्सि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताय श्रयतां प्रयान्ति
त्वामाश्रिताना न विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रिताना न विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रिताना न विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रिताना न विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रिताना न विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रिताना न विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रिताना न विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रिताना न विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रिताना न विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रिताना न विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रिताना न विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रिताना न विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रिताना न विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रिताना न विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रिताना न विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषानपहंसि तुष्टा
रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति रोगादशेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् रोगादशेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति त्वामाश्रितानां विपन्नराणा त्वामाश्रिताया श्रयतां प्रयान्ति